श्वासक्रीवायभ्याम् आरण्या ग्राम्याष्टदे तस्माद्यग्नात् सर्वभूतरितः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजु तस्मादजायत तस्मादस्वा अजायन्त जेकेतु भयागतः गावो हजग्निरे तस्मात् तस्माजाता अयावयः तं जग्निं परिघे प्रोक्षन् पुरुषं जातमग्रजः तेन देवा आयजन्त साध्यारिघयसति यत्पुरुषं यदधूमनिधाभ्यकल्पयन्न मुखं किमस्यासति किं बाहु किं ऊरु पादावुच्येते ब्राह्मणोऽस्य राजन्यः कृतः उदकस्य तद्वैश्यः पद्भ्यां पुंसौर्यो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्रां त्वाइष्टप्राणसमुखादग्निर्जायत नाभ्यासीदन्तरिक्षगुं शीर्ष्णोर्द्योः समवर्तत पद्भ्यां भूमिर्सह श्रोत्रां तथा लोका अकल्पयन्न यत्पुरुषेण हरिहा देवायज्ञवदं वद वसन्तोऽस्याश्रीराज्यं क्रीं शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधाः कृताः देवायुजग्रन्तन्वानम् अवर्णन् पुरुषं वसुमा जग्नेन जग्नमायजन्त देवास्तानि धर्माणि प्रथमान्यासन्ना देहनाकं महिमानः सजन्त पुरुषैः शान्त्याः शान्तिरे सन्ति देवाः अभ्यः संहृदः पृथिवैरसाच विश्वकर्मणः समवर्तनाग्रे दशत्वष्टा विदधद्ध्रुवमेदितमर्तस्य देवतमाजानमग्रे वेदाहवेदं पुरुषं महन्तमादित्यवणं तमसः वरसाद तमेव वेदित्वा नान्यः पन्था विद्यते यनायः प्रजापतिसरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिवसन्ति धीरा तस्मिन् हतस्तुर्भुवनानि विश्वा यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुदाय ब्राह्मैर्रुदं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन्न यस्यैवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीसते लक्ष्मी सवन्यां बहुला रे पार्श्वे नक्षत्राणि रूपमशिनो ध्यातं माशिनान्निहाण ॐ मैहाणं सर्वलोकं मैहाणं हरिः ॐ। बोलिए भक्तवत्सल भगवान।